नमस्कारः मित्राणि। अद्यापि केचन जनाः कृष्णजन्माष्टमीपर्वम् आचरन्ति। अतः वयमपि भगवन्तं कृष्णं स्मरामः। करारविन्देन पादारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि। करारविन्देन पादारविन्दं करकमलपुष्पेण पादकमलपुष्पं मुखारविन्दे विनिवेशयन्तं मुखकमलपुष्पे स्थापयन्तं वटस्य पत्रस्य पुटे शयानं वटवृक्षस्य पर्णस्य उपरि शयनं कृतवन्तं बालं मुकुन्दं मनसा स्मरामि। बालकृष्णं मनसा अहं स्मरामि इति अर्थः। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः। पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।